आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्री आदित्यहृदयस्तोत्रं प्रारम्भम्। ततोऽयुद्धपर्यन्तं संवेदन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं दैवचैत्यसमागम्य द्रष्टुमभ्यागतो रणम् उपागम्य भविद्रामम् अगस्त्यो भगवान् ऋषिः। अगस्त उवाच राम राम महाबाहो शृणुगुप्यं सनातनम् येन सर्वनरेन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सीताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्रीश तेजस्वी रश्मितो नः एष देवसुरगणा लोकं पातकवस्तिभिः एष ब्रह्मच्युष्णुश्च सोऽस्कन्दप्रजापतिः महेन्द्रो धनुधक्कालो न श्यामो यज्ञपतिः पितरो वसवस्साद्य अश्विनो मरुतो मनुः वायुर्वह्निप्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्य खगपूषा गभस्तिमान् सूर्यसदृशो बाहुः हिरण्यरेता दिवाकरः हरिदशसहस्रं शतशक्तिमरीचिमान् मदनश्शम्भुतष्टौ मातर्को विषुमान् हिरण्यगर्भशिशिरः सवनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्करशनाशनः व्योमनादस्तमो बिभे ऋग्योतिष्ठं पारयः गणदृष्टिरपामित्रवण्डवेदिर्लङ्घनः आतपे मण्डले विद्युः पिङ्गलस्तवतापनः सर्वविश्वमहातेजरतिसर्वोद्भवः नक्षत्रतारानामत्पोषुवाहनः तेजसामुत्तेजस्वी वासत्नं नमस्तुते नमः पूर्वाय गरी पश्चिमाद्रे नमः जयकृतगणपते दिनाधिपते नमः जयाय जयभद्राय हरीश्वराय नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो अग्राय वीराय सारंगाय नमो नमः नमो कब्नप्रबोधाय प्रचंडाय नमो नमः ब्रह्मेश नाचिकेताय सूर्यादित्यवचसे भास्वते सर्वभक्षाय रौद्राय वक्षेमः तमग्नाय हिमग्नाय सुकुनातापनाय स्तुगुणाय देवाय ज्योतिषांपते नमः तप्तचामिकरावाय हरये विश्वकर्मे नमस्तगोविघ्नाय रचलक्षाक्षिणे नास्यत्येष वैभूतं समयस्रवति प्रभुः पायते वर्षते च कपस्भिः येषु जगति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यान्कृत्यालोके सर्वेषु परमप्रभुः येनमावस्तुभूतेषु कान्तारेषु वयेषु कित्यं पुरुषपचसि रावचेदिते राघव पूजस्वन्मैकाग्रदेवदेवं जगवत्यं एतद्यगृतं जत्वा विद्येषु जेष्यसि स्वशने महाभावो रावणन्तमुदिष्यसि एवमुक्त्वा तदागतो जगं तदागतम् एतच्चित्तमहन्तेतनक्षसोपवर्त्य विचार्यामास सुकृतो राघवप्रतात्मान् आदित्यप्रेक्षितचेदं परमहर्षमात्मान् तिरातं यस्तु भूत्वा दण्डरथः वीर्यवान् रावणप्रेक्षुष्टात्मा जयडितं सम्पागन्तु सर्वदैत्येन महसा वधस्य कृतभूत् आतार वीरविदनिजक्षरां मुदितमनः परमं प्रविश्यमानः निशिचरिपतिसंशयं विदित्वा स्वर्गनमद्य गतो तत्परेति हरिः ओम्।